इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना कथितं यत् सेमीकण्डक्टर्स् अंतरिक्ष ड्रोन्स् इत्यादिषु उदयोन्मुख क्षेत्रेषु स्वावलम्बनं विकसित भारतस्य सुदृढाधारस्य रूपेण कार्यं करिष्यति। प्रधानमन्त्रिणा IIT छात्राः स्वनिर्णयस्य केन्द्रस्थाने राष्ट्रियहितं स्थापयितुं प्रार्थितः। झारखण्ड सर्वकारः JPSC तथा JSSC परीक्षासु अभिकथितानाम् अनियमिततानां विषये छात्रैः सह द्वितीय चरणस्य वार्तालापम् अकरोत्। हिमाचल प्रदेशस्य चम्बा मण्डले अद्य प्रातः बस दुर्घटनायां 7 जनाः मृताः, 11 जनाः व्रणिताः च अभवन्। IMD इत्यनेन अद्य राजस्थानस्य ओडिसा राज्यस्य च उपरि अत्यधिक वृष्टेः नारङ्गवर्णीया सञ्चेतना प्रदत्ता अस्ति। प्रतिकूल ऋतोः कारणात् जम्मूतः बाल्टाल नगरं प्रति अमरनाथ यात्रापि स्थगिता। अपि च पुरुषाणां जैवलिन थ्रो क्रीडायाम् आशीष यादवः संयुक्त राज्यामेरिकादेशे विश्व एथलेटिक्स अंडर-20 चैम्पियनशिप क्रीडायां रजतपदकं प्राप्तवान्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्र मोदिना अद्य IIT दिल्ली इति भारतीय प्रौद्योगिकी संस्थानस्य विद्यार्थिनः समाकारिताः यत् ते स्वनिर्णयेषु राष्ट्रहितं सर्वोपरि स्थापयन्तु। IIT दिल्ली इत्यस्य 57तमं दीक्षान्त समारोहं सम्बोधयन् श्रीमोदी अवदत् यत् प्रत्येकं सन्ततिः तात्कालिकं विशिष्टं समाह्वानं सम्मुखीकरोति, स्वस्य राष्ट्रियदायित्वं च निर्वहति। श्रीमोदी अवोचत् यत् मित्राणि अद्यतनकाले अस्माकम् आह्वानानि भिन्नानि सन्ति, अतः अस्माकं दायित्वमपि भिन्नमस्ति। जीवनस्य आगामिषु 30-35 वा वर्षेषु भवन्तः यत्किमपि करिष्यन्ति तत्सर्वम् अस्माकं विकसित भारतस्य यात्रायां प्रभावं जनयिष्यति। प्रधानमन्त्रिणा उक्तं यत् देशे नूतनानां क्षेत्राणां विकासेन युवभ्यः नूतनाः अवसराः सृज्यन्ते। सेमीकण्डक्टर, अंतरिक्ष, ड्रोन इत्यादीनां क्षेत्राणाम् उदाहरणानि उद्धृत्य सः अवदत् यत् भारतं सर्वेषु क्षेत्रेषु आत्मनिर्भरता प्राप्तये कार्यं कुर्वन् अस्ति। श्रीमोदी अवदत् यत् आत्मनिर्भरतायाः अयमुपक्रमः विकसित भारतस्य निर्माणार्थं दृढाधारस्य कार्यं करिष्यति। आज भारत इकोनॉमिक सेल्फ रिलायंस, टेक्नोलॉजिकल सेल्फ रिलायंस, इंडस्ट्रियल सेल्फ रिलायंस, ऐसे हर सेक्टर में आत्मनिर्भर बनने के लिए काम कर रहा है। यही विकसित भारत की मजबूत नींव का सबूत है। इस मजबूत नींव पर आपको एक भव्य सुंदर विकसित भारत का निर्माण करना है। अर्धचालक क्षेत्रम् अपि उदाहरणम् अस्ति। यदा वयम् अस्मिन् दिशि पदानि स्वीकृतं तदा केचन जनाः तस्मिन् विषये प्रश्नं कृतवन्तः यत् भारतं तत्कर्तुं न शक्नुयादिति, परन्तु अद्य प्रथमे अर्धचालक एककेषु उत्पादनम् आरब्धमस्ति। अहं च दृढतया विश्वसिमि यत् चिप्स्तः जहाजपर्यन्तं सर्वमपि अत्रैव विनिर्मितं भविष्यति। सेमीकंडक्टर सेक्टर का उदाहरण भी हमारे सामने है। जब हमने इस दिशा में कदम बढ़ाया तो कुछ लोगों ने सवाल उठाए, कहा गया भारत ये नहीं कर पाएगा, लेकिन आज पहली सेमीकंडक्टर यूनिट्स में प्रोडक्शन शुरू हो चुका है और मैं साफ मानता हूं चिप से लेकर के शिप तक सब कुछ यहीं पर आप ही के हाथों से बनेगा। और कहीं कोई युवा पूरे आत्मविश्वास से कह रहा है, फर्स्ट इन माय ब्लड लाइन टू मेक अ चिप इन इंडिया। श्रीमोदिना सामाजिक सञ्चार माध्यम युगे ये विक्षेपाः उत्पद्यन्ते तेषां विषये अपि प्रोक्तम्। सः अवदत् यत् छात्राः वेतनस्य, कार्यस्य, कार्यक्षेत्रस्य वा आधारेण अन्यैः सह स्वस्य तुलनां परिहरन्तु। यदा वयं महत् लक्ष्यं प्राप्तुं प्रस्थास्यामः तदा एकः प्रमुखः विक्षेपः उत्पद्यते।
अस्मिन् अवसरे शिक्षामन्त्री प्रह्लाद जोशी उक्तवान् यत् प्रधानमन्त्रिणः दृष्टिकोणेन भारतस्य शिक्षा व्यवस्था शिक्षार्थी केन्द्रिता अनुसन्धान आधारिता भविष्योन्मुखा च अभवत्। तेनोक्तं यत् प्रधानमन्त्रिणा देशस्य संस्थानेषु नूतनः आत्मविश्वासः जागरितः। अत्रावसरे प्रधानमन्त्रिणा IIT डेल्ही इत्यत्र परम प्रज्ञा इति उच्च दक्षतायुक्तस्य संगणक सौविध्यस्य उद्घाटनमपि कृतम्। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। झारखण्डे JPSC JSSC इति परीक्षासु कथितासु अनियमिततासु प्रवर्तितः गतिरोधः सम्प्रति समाधानं प्रति गच्छति। अद्य राज्य प्रशासनस्य विरोधं कुर्वतां छात्राणां विविध समूहानां च मध्ये उच्चस्तरीय वार्तायां द्वितीय चक्रं सम्पन्नम्। अद्य रांचीनगरस्य राज्यातिथिगृहे प्रशासनस्य मन्त्रि विशेष समित्याः छात्र संघटनानां च मध्ये द्वितीय चक्रस्य वार्ता सकारात्मक वातावरणे समाप्ता। सर्वकारपक्षतः मन्त्रिणः व्यापक परीक्षा परिष्काराय स्वप्रतिबद्धतां स्पष्टीकृतवन्तः। पारदर्शिता सुनिश्चेतुं सर्वकारेण आधिकारिक प्रतिक्रिया ईमेल ID अपि प्रकाशिता, यत्र छात्राः सर्वे हितधारकाः च स्वप्रतिवेदनं दातुं शक्नुवन्ति। एतेषां परामर्शाणाम् आधारेण सर्वकारः अन्तिम निर्णयं करिष्यति, यस्य अध्यक्षता मुख्यमन्त्री हेमन्त सोरेनः करिष्यति। छात्रप्रतिनिधिभिः वार्तायां सन्तुष्टि प्रकटिता, परं तेषाम् अभियाचना विषये लिखितः आदेशः यावत् न प्राप्यते तावत् तेषां शान्तिपूर्णः विरोधः निरन्तरं भविष्यति इति तेषां कथनम् आसीत्। गृह सहकारिता मन्त्री अमित शाहः विश्वासं प्रकटितवान् यत् अम्ब्रेला ऑर्गनाइजेशन इति छत्र संघटनानि आधुनिक पारदर्शक विश्वसनीय सेवा प्रदातुं नागर बैंक क्षेत्रं क्रान्तिं करिष्यन्ति। अम्ब्रेला ऑर्गनाइजेशन इति संघटनम् अनेकैः स्वतन्त्रैः सहकारी संस्थाभिः निर्मितं केन्द्रीय शासकीय समर्थक संस्थानं वा भवति। मुम्बई नगरस्य दुर्ग क्षेत्रे राष्ट्रिय नगर सहकारी वित्त विकास निगमस्य नूतन कार्यालय संकुलस्य उद्घाटनं कुर्वन् गृहमन्त्री अमित शाहः सहकारी क्षेत्रस्य शक्तिं प्रकाशयन् अवदत् यत् लघुनिवेशकानां संग्रहेण बृहद् व्यापाराणां कृते बृहत् धनं संग्रहीतुं शक्यते। हिमाचल प्रदेशस्य चम्बा जनपदे अद्य प्रातः बस दुर्घटनायां 7 जनाः मृताः, 11 जनाः च व्रणिताः। इयं दुर्घटना प्रातः सपाद 7 अभवत्। प्रारम्भिक सूचनानुसारं बसयानं बैरागढ़तः चम्बानगरं प्रति गच्छति स्म। चालुवांज समीपे बसयानम् अनियन्त्रितं जातं, ततः यानं मार्गाद् अधः अन्यस्मिन् मार्गे गतम्। दुर्घटनायाः कारणानाम् अन्वेषणं क्रियते। मृतानाम् अभिज्ञानम् इदानीमपि न ज्ञातम्। राष्ट्रपतिः द्रौपदी मुर्मुः प्रधानमन्त्री नरेन्द्र मोदी च अस्यां दुर्घटनायां गहनं दुःखं प्रकटितवन्तौ। भारत ऋतुविभागेन अद्य राजस्थान ओडिशा प्रदेशयोः प्रचण्ड वृष्टेः नारंगवर्णीया पूर्वसञ्चेतना प्रदत्ता। ऋतुविभागस्यानुसारम् अद्य लक्षद्वीपे, उत्तरान्तरीये कर्णाटके, तमिलनाडु प्रदेशे, पुदुच्चेरी प्रदेशे, करैक्कले च विद्युद्योतनेन सह वृष्टिः भवितुमर्हति। आगामि 2-3 दिनेषु देशस्य विभिन्नेषु भागेषु मेघगर्जनेन, विद्युत्पतनेन च सह प्रचण्ड वृष्टिः भविष्यति इति ऋतुविभागेन पूर्वानुमानं प्रकटितम्। जम्मू श्रीनगर राष्ट्रिय राजमार्गस्य अनेक स्थानेषु प्रतिकूल ऋतोः कारणात् मार्गावरोधेन अद्य जम्मूतः बाल्टाल पर्यन्तम् अमरनाथ यात्रा स्थगिता। परं बाल्टालतः पवित्र गुहातीर्थ पर्यन्तं यात्रा यथावत् प्रवर्तते। अद्य प्रातः आरभ्य 2,200 तीर्थयात्रिणः प्रार्थनां कृतवन्तः। पूर्वमेव तीर्थं गतानां तीर्थयात्रिभ्यः बाल्टालतः जम्मूनगरं प्रति आगन्तुम् अनुमतिः वर्तते। अमेरिका देशस्य यूजियन नगरे प्रचलितायां विश्व एथलेटिक्स अंडर 20 चैंपियनशिप क्रीडायां तृतीये दिने भारतेन स्वस्य पदकाभियानं समारब्धम्।
पुरुषाणां जैवलिन थ्रो इति स्पर्धायाम् आशीष यादवः रजतपदकं प्राप्तवान् 19 वर्षीयः आशीषः तृतीय प्रयासे 74.09 मीटरमितं व्यक्तिगतं सर्वोत्तमक्षेपं प्राप्य द्वितीयस्थानं सम्प्राप्तवान्। आशीषः अस्मिन् स्पर्धायां रजतपदकं प्राप्तवान्। सः नीरज चोपड़ा इत्यस्य पश्चात् द्वितीयः भारतीयः अभवत् इति वार्ताः।